हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसादनम् प्रणो देवी सरस्वती वाजेर्वाजिनीवती धीनामविद्यवतु गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ऐन्द्राग्नन्वादशकपालं वैश्वदेवं चरुमिन्द्राय सुनासीराय पुरोडाशन्वादशकपालं वायव्यं वयः सौर्यमेककपालं द्वादशगवगुंसेदं दक्षिणाग्नेयमष्टाकपालं निर्वपतिरौद्रङ्गावेधुकं चरुमैन्द्रं दधिवारुणय्यवमयं चरुं महिने दक्षिणाये देवा पुरस्तदोऽग्निनेत्रा दक्षिणसदो यमनेत्राः पश्चात् सदः सवितृनेत्रा उत्तरसदो वरुणनेत्रा उपरिषदो बृहस्पतिनेत्रा रक्षोहणस्ते नः पान्तु तेनो वन्तु तेभ्यो नमस्तेभ्यः स्वाहा समूढकं रक्षः सन्दग्धकं रक्ष इदमहकं रक्षो विसन्दहाम् अग्नये रक्षोघ्ने स्वाहा यमाय सवित्रे वरुणाय बृहस्पतये दुवस्वते रक्षोघ्ने स्वाहा पृष्टिवाही रथो दक्षिणा देवस्य त्वा सवितुः प्रसवेश्विनो बाहुभ्यां पूर्ष्णो हस्ताभ्यागं रक्षसो वधञ्जोमिहतगं रक्षो वदिष्म रक्षो यद्वस्ते तद्दक्षिणा धात्रे पुरोडाशन्वादशकपालं निर्वपत्यनुमत्ये चरगं राकाये चरगं सिने बाल्ये चरुं गोह्वै चरुं मिथुनौ गावौ दक्षिणाग्ना वैष्णवमेकादशकपालं निर्वपत्यैन्द्रा वैष्णवमेकादशकपालं वैष्णवं त्रिकपालं वामनो महे दक्षिणाग्ने सोमेयमेकादशकपालं निर्वपते इन्द्रा सोमेयमेकादशकपालकं सौम्यं चरुं बभ्र दक्षिणा सोमा पौष्णं चरुं निर्वपत्यैन्द्रा पौष्णं चरुं पौष्णं चरुश्यामो दक्षिणा वैश्वानरं द्वादशकपालं निर्वपति हिरण्यं दक्षिणा वारुणय्यवमयं चरुमश्वो दक्षिणा सपत्यं निर्वपति ब्रह्मणो ग्रहेशति पृष्ठो दक्षिणैन्द्रमेकादशकपालकं राजन्यस्य ग्रहरक्षो दक्षिणा लिप्तं चरुं महिष्ये ग्रहे धेनुर्दक्षिणानैरतं चरुं वरिनित्ये ग्रहे कृष्णानां व्रीहीणान्नखनिर्मिन्नं कृष्णाकूटा दक्षिणाग्नेयमष्टाकपालकं सेनान्यो ग्रहे हिरण्यं दक्षिणा वारुणन्दशकपालकं सूतस्य गृहे महानिरष्टो दक्षिणावार्तकं सप्तकपालं ग्रामण्यो कृष्णर्दक्षिणा सावितं द्वादशकपालं शत्रुर्गृह उपध्वस्तो दक्षिणाश्विनद्विकपालकं सङ्ग्रहेतुर्गृहे सवाप्यो दक्षिणा पौष्णं चरुं भागस्य गृहे श्यामो दक्षिणा रौद्रङ्गावेधुकं चरुमक्षावापस्य गृहे शबल उद्वारो दक्षिणेन्द्राय सुत्राम्ने पुरोडाशमेकादशकपालं प्रतिनिर्वपतेन्द्रायागं होमुचेयन्नो राजा वृत्रः राजा भूत्वा वृत्रं मध्यान्मयित्रावारसपत्यं भवविश्वेतायै श्वेतवत्सायै दुःखे स्वयं मूर्ते स्वयं मथित आज्य आश्वत्थे पात्रे चतुस्रक्तौ स्वयमवन्नायै शाखायै कर्णागश्च दण्डुलान् विचुनयाद्ये कर्णाः पयसि वारस्पत्यो ये कर्णाः आज्ये मैत्र स्वयं कृता मेदर्भवति स्वयं बर्हिः
स्वयं कृत इद्मस्यैव श्वेता श्वेतवत्सा दक्षिणा अग्नये ग्रहपतये पुरोडाशमटाकपालनिर्मपमधिकृणाम्रेहीणागं सोमाय वनस्पतये श्यामाकञ्चरविंसमित्रे सत्यप्रसवाय पुरोडाशन्वादशकपालवाशूनाम्रेहीणां मृद्राय पशुपतये कावेरुकञ्चरं बृहस्पतये वाचस्पतये नैवारञ्चरमिन्द्राय ज्येष्ठाय पुरोडाशमेकादशकपाल महाव्रेहीणां मित्राय सत्यायां बालाञ्चरं वरुणाय धर्मपतये यौमयञ्चरगुं सविता त्वा प्रसवानागुं सुमतामग्निर्ग्रहपतीनागुं सोमो वनस्पतीनागुं रुद्रः पशूनां बृहस्पतिर्वाचामिन्द्रो ज्येष्ठानां मित्रः सत्यानां वरुणो धर्मपतीनाय वसुवस्तत इममामुष्यायणमनमित्राय सुमध्वं महते क्षत्राय महताधिपत्याय महते जानराज्यायैषवो भरता राजा सोमोऽस्माकं ब्राह्मणानां राजा प्रतित्यं नाम राज्यमदाय स्वान्तनुवं वर्णो अजिश्रेक्षते मित्रस्य प्रत्या भूमा मन्महे महतर्तस्य नाम सर्वे व्राता वरुणस्याभो वन्विमित्र एवैरनातिमतारीतसुषुदन्त यज्ञयातेन व्यत्रितो धरिमाणन्न आनड्विष्णो प्रमोसि विष्णो क्रान्तमसि विष्णोर्विक्रान्तमसि अर्थे तस्थापां पतिर्वृषा स्थापो देवेर्मधुमदेर्नन्नो राजसूयाय चितानाः याभिर्मित्रा वरुणाभभ्यसिञ्चनयाभिर्नमनयन्नत्यरादेः राष्ट्रदास्तराष्ट्रं दत्त स्वाहा राष्ट्रदास्तराष्ट्रममुष्मै दत्ता देवीरावस्सं मधुमतेर्मधुमते विसृज्यध्वं महिवर्चः क्षत्रियाय वन्वाना अनादृष्टास्ति ततोर्जस्वतीर्महिवर्चः क्षत्रियाय ददतेरनिभृष्टमसि वाचो बन्धुस्तभोजाः सोमस्य धात्रमसि शुक्रावः शुक्रेणोत्पुनामि चन्द्राश्चन्द्रेणामृता अमृतेन स्वाहा राजसूयाय चितानाः स्थमादोद्युम्निरोर्ज एता अनिवृष्टा अपस्यवोऽवसानः पस्यासु चक्रे वरुणसतस्थमपागं शिशुर्मातृतमा स्वन्तः क्षत्रस्योर्पमसि क्षत्रस्य योनिरस्याविन्नो अग्निर्ग्रहपतिराविन्न इन्द्रो बुद्धश्रवा आविन्न पूषाश्ववेदा आविन्नो मित्रावरुणामृता वृथा वाविन्नेत्या वा पृथिवीर्तव्रते आविन्ना देव्यर्विश्वरूप्याविन्नो यमसा वामुष्यायणोऽस्याम् राष्ट्रे महते क्षत्राय महत आधिपत्याय महते जानराज्यायैषवो भरता राजा सोमोऽस्माकं ब्राह्मणानां राजेन्द्रस्य वज्रोऽसवार्तघ्नस्त्वयायं वृत्रं वध्याच्छत्वबाधनास्तपातमा प्रत्यञ्चं पातमातिर्यञ्च मन्वञ्चं मा पाददिग्भ्यो मा पातविश्वा व्योमानाष्ट्राभ्यः पादहिरण्यवर्णापुषसाम्योगेयस्थूणा भजितौ सूर्यस्यारोहतं वरुणमित्रगर्तं ततश्चक्षाथा परिदिन्दितिं च स
समिधमातिष्ठगायत्रे त्वा छन्दसामवदत्रिवत्स्तोमोरतन्तरगं सामाग्निर्देवता ब्रह्मद्रविणमुक्रामातिष्ठ दृष्टत्वा छन्दसामवतु पञ्चदशस्तोमो बृहत्सामेन्द्रो देवता क्षत्रं द्रविणं विराजमातिष्ठ जगदे त्वा छन्दसामवतु सप्तदशस्तोमो वै रूपकं साममरुतो देवता विद्रविणमुदेशेमातिष्ठानुष्टुप्त्वा छन्दसामवत्वेकविपुंशस्तोमो वैराजकं साममित्रावरुणो देवता बलं द्रविणमूर्ध्वामातिष्ठमन्त्रिस्त्वा छन्दसामवतत्रिणवत्रयस्त्रिपुंशौ स्तोमहुषाक्वररैवते सामने बृहत्पतिर्देवता वर्षोद्रविणमीदृं च ज्ञातृं चैतादृं च प्रतिदृं च मितश्च संवितश्च सबराः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्माकश्च सत्यश्चर्तपाश्चाद्यकुंहाः अग्नये स्वाहा सोमाय स्वाहा पित्रे स्वाहा सरस्वत्यै स्वाहा पूष्णे स्वाहा बृहस्पतये स्वाहेन्द्राय स्वाहा घोषाय स्वाहा श्लोकाय स्वाहा गुंशाय स्वाहा भगाय स्वाहा क्षेत्रस्य पदये स्वाहा पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्यः स्वाहा सनिभ्यः स्वाहौषधेभ्यः स्वाहा वनस्पतेभ्यः स्वाहा चराचरेभ्यः स्वाहा परिप्लवेभ्यः स्वाहा सरीसृपेभ्यः स्वाहा सोमस्य त्रिशिरसि तवेव मे त्रिशिर्भूयादमृतमसि मृत्योर्मापाख्यवेष्टादन्तशोकानिलस्वन्नमुचे शिरः सोमो राजा वरुणो देवाधर्मसुवश्च ये ते ते वाचकं सुवन्तान् ते ते प्राणकं सुवन्तान् ते ते चक्षुः सुवन्तान् ते ते श्रोत्रकं सुवन्ताकं सोमस्य त्वा जुम्नेनाभिषिञ्जां जग्नेस्तेजसा सूर्यस्य वर्चसेन्द्रस्येन्द्रियेण मित्रावरुणयोर्वीर्येण मरुतामोजसा क्षत्राणां क्षत्रपतिरस्य दिवस्पाहि समाववृत्रन्न धराकुदीचेरं बुद्धियमनुसञ्चरं ते स्ताः पर्वतस्य वृषभस्य पृष्ठेनावश्चरन्ति स्वसि च इयानाः रुद्रयत्ते क्रये परं नाम तस्मै हुतमसि यमेष्टमसि प्रजापतेन त्वरेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहमस्तन्नो अस्तु वयज्ञस्यामपतयोरयीणाम् इन्द्रस्य वज्रो शिवार्धघ्नस्तन्हृदयायं वृत्रं मध्यान्मित्रावरुणयो स्वा प्रशास्त्रो प्रशिषाय लक्ष्म्ययज्ञस्य योगेन विष्णो क्रमोऽसि विष्णो क्रान्तमसि विष्णो विक्रान्तमसि मरुतां बसवेशेषमाप्तं मनस्समहमिन्द्रियेण वीर्येण पशूनां मञ्जरसि तवेव मे मञ्जर्भूयान्नमो मात्रे पृथिव्ये माहं मातरं पृथिवी गुंसिगुंसिषं माता पृथिवी गुंसीदयरस्यायुरस्यायुर्मेधेह्योर्गस्योर्जं मेधेहि वङ्गशिवर्चोऽसि वर्चो मैधेह्यग्नये गृहपतये स्वाहा सोमाय वनस्पतये स्वाहेन्द्रस्य बलाय स्वाहा मरुतामोजसे स्वाहा पुंसश्वसुरन्तरिक्षसद्धोता वेदिशततिथिर्दुरोणसत दृषत्वरसदृतसत्व्योमसदब्जा गोजारुतजा अत्रिजारतं बृहद मित्रोऽसि वरुणोऽसि समहं विश्वैर्देवैः
क्षत्रस्य योनिरसिस्यो नामासीद सुषदामासीदमात्वाहि पुंसेन्माहि पुंसेन्यशसाधृतव्रतो वरुणः पस्यास्वा साम्राज्याय सुक्रतुर्ब्रह्मा त्वगुं राजन् ब्रह्मासि सवितासि सत्यसवो ब्रह्मा त्वगुं राजन् ब्रह्मासीन्द्रोऽसि सत्यौजा ब्रह्मा त्वगुं राजन् ब्रह्मासि मित्रोऽसि सुषेवो ब्रह्मा त्वगुं राजन् ब्रह्मासि वरुणोऽसि सत्यधर्मेन्द्रस्य वज्रोऽसि वार्त्रघ्नस्तेन मे रथ्यदिशोऽभ्ययगुं राजा भूत्सु श्लोका सुमङ्गला सत्यराजान अपान्नत्रे स्वाहोर्जो नप्त्रे स्वाहाग्नये गृहपतये स्वाहा आग्नेयमष्टाकपालं निर्वपति हिरण्यं दक्षिणा सारस्वतं चरुं वत्सतरे दक्षिणा सावित्रं द्वादशकपालमुपध्वस्तो दक्षिणा कोष्णं चरुग्श्यामो दक्षिणा वारस्पत्यं चरुंशतिपृष्ठो दक्षिणैन्द्रमेकादशकपालं वृषभो दक्षिणा वारुणं दशकपालं महानिरष्टो दक्षिणा सौम्यं चरुं बभ्रुर्दक्षिणा त्वाष्टमष्टाकपालकं षण्ढो दक्षिणा वैष्णवन्द्रकपालं वामनो दक्षिणा सत्यो दीक्षयन्ति सद्यः सोमं क्रीडन्ति पुण्डरिस्रजां प्रयच्छति दशभिर्वत्सरे सोमं क्रीणाति दशपेयो भवति शतं ब्राह्मणाप्यवन्ति सप्तदशकस्तोत्रं भवति प्राकाशावद्धर्यवे ददाति स्रजमुत्कात्रे रुक्मगुंहोत्रेष्वं प्रस्तोत्रप्रतिहर्तव्यान् द्वादशपष्ठौ हेर्ब्रह्मणे वशामि वरुणाय ऋषभं ब्राह्मणाच्छपुंसिने वाससेनेष्टाभोत्रभ्यस्तूर्यवाचितमच्छावाकाय नट्वाहमग्नेघे भार्गवो भवति शायन्तेयं ब्रह्मसामं भवति वारवन्तेयमग्निष्टोमसामगुं सारस्वतीरपो गृह्णाति आग्नेयमष्टाकपालं निर्वपति हिरण्यं दक्षिणैन्द्रमेकादशकपालं वृषभो दक्षिणा वैश्वदेवं चरुं विसङ्गेवष्टौ हि दक्षिणा वैत्रावरुणीमामिक्षा वशा दक्षिणा वारस्पत्यं चरुगुंशतिपृष्ठो दक्षिणादित्यां मलहां गर्भिणीमालपते मारुतीं वृष्टिं पष्टौ हि मश्विभ्यां पूर्णे पुरोडा द्वादशकपालं निर्वपति सरस्वते सत्यवाचे चरुगुं सवित्रे सत्यप्रसवाय प्रोढाशं द्वादशकपालं निसृधन्वगुं शस्करदक्षिणा आग्नेयमष्टाकपालं निर्वपति सौम्यं चरुगुं सावित्रं द्वादशकपालं वारस्पत्यं चरुं त्वाष्टमष्टाकपालं वैश्वानरं द्वादशकपालं दक्षिणोरथवाहनबाहो दक्षिणा सारस्वतं चरुं निर्वपति पौष्णं चरुं मैत्रं चरुं वारुणं चरुं क्षयेत्रवत्यं चरुमादित्यं चरुमुत्तरोरथवाहनबाहो दक्षिणा स्वाद्वेन् त्वा स्वादुना तीव्रान् तीव्रेणामृतामृतेन सोमेन सोमो शश्विभ्यां वच्चस्व सरस्वत्यै वच्चस्वेन्द्राय सुत्राम्ने वच्चस्व पुनातुते सूर्यस्य दुहिता वारेण शश्वतातना वायुः पूर्वः पवित्रेण प्रत्यं सोमो अतिद्रुतः इन्द्रस्य युज्यः सखा कुविदङ्गयवन्तो यवञ्चित्यथादाञ्चन पूर्वं वियूया इहे हैषां कृणत भोजनानि ये बर्हिषो नमो वृत्तिन्न जग्मुः
आश्विनन् धूम्रमालपदे सारस्वतं मेषमहेन्द्रवृषभमहेन्द्रमेकादशकपालं निर्वपति सावित्रं द्वादशकपालं वारुणं दशकपालं सोमप्रतीकाः पितरस्तृप्णुतवडपादक्षिणा अग्ना विष्णो महितत्वा महित्वं वेतं घृतस्य गुह्यानि नाम दमे दमे सप्तरत्नादधाना प्रतिवाञ्जग्वा घृतमाचरण्येत अग्ना विष्णो महितामप्रियं वेथो घृतस्य गुह्याजुषाणा दमे दमे सुष्ठुतेर्वा वृधाना प्रतिवाञ्जग्वा घृतमुच्चरण्येत प्रणो देवी सरस्वती वाजभिर्वाजनेपदे हीनामवित्यहतो आनो दिवो बृहदः पर्वतादा सरस्वती रतागन्तु यज्ञम् हवन् देवी चजुषाणा घृतादे शक्मान्नो वाजमुषते ऋणोदो बृहस्पते विश्वस्वनो हव्यानि विश्वदेव्या स्मरत्नानि दाशुषे एवा पित्रे विश्वदेवाय वृष्णे यज्ञैर्विधे मनमसा हविर्भिः बृहस्पते सुप्रजा वीरवन्तो वयग्गस्यामपतयोरयेणाम् बृहस्पते हरियधर्योरर्हाद्युमद्विभाधिक्रतुमज्जनेषु यद्येदयच्छवसर्त प्रजा ततस्मात्द्रविणन्धे चित्रम् आनो मित्रावरुणा घृतैर्गव्योतिमुक्षताम् मध्वारजागुंसि सुक्रतो प्रवाहवासि श्रुतं जेवसेन आनो गव्योतिमुक्षतं घृतेन आनो जने श्रवयतय्यवाना श्रुतं मे मित्रावरुणा हवेम अग्निं वपूर्यङ्गिरा देवमीडे वसूनाम् सपर्यन्तः पुरप्रियं मित्रं नक्षेत्र साधसम् मक्षूदेववतो रथः शूरो वा पृत्सुकासुचिता देवानाय इन्मनो यजमान इयक्षत्रभीजयज्वनो भुवता न यजमानरिष्यसि न सुन्दान देवयो असदत्र सुवीर्यमुतत्यदाश्वश्रियम् न किष्टं कर्मणा न शन्न प्रयोशन्नयोषते उपक्षरन्ति सिन्धवो मयो भुव ईदानं च रक्षमाणं च धेनवः पृणन्तं च बपुरं च श्रवस्य वो कृतस्य धारा उपयन्ति विश्वतः सोमारुद्रा विबृहतं विशोचेममेवायानो गयमाविवेश आरे बाधेतानरतिर्मराजये कृतञ्चिदेन प्रमुक्तमस्मद सोमारुद्रा युवमेतान्यस्मे विश्वातनूषु भेषजानि धत्तम् अवस्यतं मुञ्चतं यन्नो अस्ति तनोषु बद्धं कृतमेनो अस्मद सोमाभूषणा जननारयीणाञ्जनना दिवो जनना पृथिव्याः जातौ विश्वस्य भुवनस्य गोपौ देवा अकृण्वन्नमृतस्य नाभिम् इमौ देवौ जायमानौ जुषन्ते मौ तमागुंसि गोहतामजुष्टा आभ्यामिन्द्रः पक्वमामा स्वन्तः सोमा पूषभ्याञ्जनदुश्रियासु अनुमत्या उश्रियासु श्रीगुरुभ्यो नमः हरिः ओम् युञ्जानः प्रथमं मनस्तत्त्वाय सविता धियः अग्निं ज्योतिर्निचाय्य पृथिव्या अध्याभरत युक्त्वा यमनसा देवान् सुवर्यतो धिया दिवम् गृहज्योतिः करिष्यतः सविता प्रसुवादितान्
युक्तेन मनसा वयं देवस्य सवितुः सवे सुवर्गेयाय शक्त्यै युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चितः विहोत्रा तदेव युना विदेह इन्मही देवस्य सवितुः परिष्कृतिः युजे वां ब्रह्मपूर्व्यं नमोभिर्विश्लोकायन्ति पथ्ये वसूराः शृण्वन्ति विश्वे अमृतस्य पुत्रा आये धामानि दिव्यानि तस्थुः यस्य प्रयाणमन्वन्य इद्ययुर्देवा देवस्य महिमानमर्चतः यः पार्थिवानि विममे रजागुंसि देवः सविता महित्वना देवसविता प्रसुवयज्ञं प्रसुवयज्ञपतिं भगाय दिव्यो गन्धर्वः केतवो केतन्नः पुनातु वाचस्पतिर्वाचमज्जस्वदातिनः इमन्नो देवसवितर्यज्ञं प्रसुवदे वायुवगुं सखिविदगुं सत्राजितं धनजितगुं सुवर्जितम् ऋचास्तोमं समर्थय गायत्रेण रथन्तरं बृहद्गायत्रवर्तने देवस्य त्वा सवितुः प्रसवे श्नोर्बाहुभ्यां पूष्णोस्ताभ्यां गायत्रेण छन्दसा रेङ्गिरस्वरभ्रिरसिनारिरसि पृथिव्याः सदस्तान्यम्बुरेश्यमङ्गिरस्वरा भरत्रैष्टुभेन त्वा छन्दसा रेङ्गिरस्वद्बभ्रिरसिनारिरसि त्वया वयगुं सहस आग्निगुं शकेम खनितुं पुरेश्चन्द्रागरेण त्वा छन्दसा ददेङ्गिरस्वत्थस्त आदाय सविता बिभ्रतभृगं हिरण्यये तया ज्योतिरजस्रमितग्निं घात्वेन आभरानुष्टुभेन त्वा छन्दसा ददेङ्गिरस्वत इमामगृह्णन् रशनामृतस्य पूर्व आयुषि विदथेषु कव्या तया देवाः सुतमा बभूवरऋतस्य सामन्सरमारपन्ते प्रभूर्तं वाजन्नात्र ववरिष्ठामनुसम्मदम् दिवि ते जन्म परममन्तरिक्षेणाभिः पृथिव्यामधियोनिः युञ्जाधूम्रासवैयोमस्मिन् यामे वृषण्वसु अग्निं भरन्तमस्वयं योगे योगे तमस्तरं वाजे वाजे हवामहे सखाय इन्द्रमूदये प्रतोर्पन्ने ह्यवक्रामन्नशस्ते रुद्रस्य गाणपत्यान्मयो भूरेः पूर्वन्तरिक्षमन्वे स्वस्ति गव्यो निर्भयानि कृण्वन् ऊष्णा सयुजा सह पृथिव्या सहस्थादग्निं पुरेशमङ्गिरस्वरच्छे अग्निं पुरेशमङ्गिरस्वरच्छे मोऽग्निं पुरेशमङ्गिरस्वद्भरिष्यामोऽग्निं पुरेशमङ्गिरस्वद्भरामः अन्वग्निरुषसामग्रमक्षरन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुत्रा च रश्मिरनुद्यावा पृथिवी आतताना आगत्य वाज्यध्वनः सर्वामृधो विधूनुते अग्निगुं सठस्थे महति चक्षुषा निचिकीषते आक्रम्य वाजिन् पृथिवीमग्निमिच्छरुचा त्वम् भूम्यावृत्वायनो ब्रूहि यतः खनामतं वयम् द्यौस्ते पृष्ठं पृथिवी सधस्थमात्मान्तरिक्षं
अन्तरिक्षगुं समुद्रस्ते योनिः विख्याय चक्षुषा त्वमभितिष्ठपृतन्यतः उत्क्राममहते सौभगायास्मात्स्थानात् विनोदावाजन् मयकस्यामसुमतो पृथिव्या अग्निं खनिष्यन्त उपस्थे अस्याः उदक्रमे द्रविणोदावाज्यर्वाकस्य लोकगुं सुकृतं पृथिव्याः ततः खलेम सुप्रतीकमग्निगुं सुपोरुहाणाधिनाक उत्तमे अपो देवीरुपसृज मधुमतीरयक्ष्माय प्रजाभ्यः तास्गस्थानादुज्यहतामोषधयस्तु विप्पलाः जिघर्म्यग्निं मनसा घृतेन प्रदिक्षन्तं भुवनानि विश्वा पृथुन्तिरश्चावयसा बृहन्तं यजिष्ठमन्दकं रभसं विदानम् आत्वा जिघर्मि वचसा घृतेन रक्षसा मनसा तज्जुषस्व मर्यश्री स्पृहयत्वर्णो अग्निर्नाभिमृशे तनुवाजर्हृषाणः परिवाजपदेः कविरग्निरहव्यान्यक्रमेण दधद्रत्नानि दाशुषे परित्वाग्ने पुरं वयं विप्रगुं सहस्य धीमहि नृषद्वर्णं दिवे दिवे भेत्तारं भङ्गुरावतः त्वमग्नेद्युभिस्त्वमाशुषुक्षणिस्त्वमध्यस्त्वमश्मनस्पये त्वं वनेभ्यस्त्वमोषधेभ्यस्त्वं नृणान्द्रपदे जायसे शुचिः देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् पूष्णोत्ताभ्यां पृथिव्याः सधस्थेऽग्निं पुरीष्यमङ्गिरस्वत्खनामे ज्योतिष्मन्तन्त्वाग्ने सुप्रतीकवजस्रेण भानुनारी जानम् शिवं प्रजाभ्यो हि गुंसन्तं पृथिव्याः सधस्थेऽग्निं पुरीष्यमङ्गिरस्वत्खनामे अपां पृष्ठमसि सप्रथा उर्वग्निं वरिष्यतपरावपिष्ठम् वर्धमानं महआच पुष्करं दिवो मात्रया वरिणा प्रधस्व शर्मजस्थो वर्मजस्थो अच्छिद्रे बहुले उभे यजस्वती संवसाधां भर्तमग्निं पुरीष्यम् संवसाधागुं सुवर्विदा समीचे पुरसात्मना अग्निमन्तर्भरिष्यन्ति ज्योतिष्मन्तमजः समिता पुरीष्योऽसि विश्वभराः अथर्वा त्वा प्रथमो निरमन्थदग्ने त्वामग्ने पुष्करादद्यथर्वा निरमन्थता मूर्ध्ना विश्वस्य वाघतः तमत्वा दध्यं ऋषिः पुत्र एधे अथर्वणः रुद्रहणं पुरन्दरम् तमत्वा पाथ्यो वृषा समेधेदस्य हन्तमम् धनञ्जयगुं रणे रणे सीदहोतस्व उलोके चिकित्वान् साधया यज्ञगुं सुकृतस्य योनौ भावीर्देवान् हविषाय चास्यग्ने बृहज्जनमाने वयोधाः निहोता होतृषदने विधानस्त्वेषोदीदिवागुम् असरत्सु दक्षः
अदब्धव्रतप्रमतिर्वसिष्ठः सहस्रं भरः शुचिर्वो अग्निः सकुंसेदस्व महागुम् असि शोचस्वदेव वीतमः विधूममग्ने अरुषम्येऽध्यसृज प्रशस्तदर्शतम् जनिष्वाहिजेन्यो अग्रे अह्नागुंहितो हितेष्वरुषो वनेषु दमे दमे सप्तरत्ना दधानोऽग्निरहोता निशसादाय जीयान् सन्ते वायुर्मातरिष्वा दधातु तानायैर्दयं यद्विलिष्टम् देवानायश्चरति प्राणतेन तस्मै चरे विवषणस्त्वतोभ्यम् सुजातो ज्योतिषा सह शर्मवरोथमासतस्सुवः वासो अग्ने विश्वरूपगुं संययस्व विभावसो उदुतिष्ठस्वध्वरावानो देव्या कृपा दृशे च भासा बृहता सुशुक्वनिराग्नेया हि सुषस्तिभिः ऊर्ध्व ऊष्ण ऊतये तिष्ठा देवो न सपिता ऊर्ध्वो वाजस्य सनिताय दन्यभिर्वागद्भिर्विह्वयामहे स चातो गर्भो असिरोदस्योरग्ने चारुर्विभृत ओषधीषु चित्रशिशुः परितमाकस्य क्तः प्रमातृभ्यो अधिकनिक्रदत्काः शिरो भव वेट्मङ्ग आशर्भव वाजर्वन् पृथुर्भव सुषदस्त्वमग्नेः पुरीशवाहनः शिवो भव प्रजाभ्यो मानुषेभ्यस्त्वमङ्गिरः माञ्जावा पृथिवी अभिशोषचो मान्तरिक्षं वा वनस्पतीना प्रयतु वाजे कनिक्रतन्नानतत्रासभवत्वा भरन्नग्निं पुरेशं आपाद्यायुषः पुरा रासवो वाङ्गनिक्रदत्सयुक्तो वृषणारथे सभामग्निं पुरेश्चमाशुर्दूतो वहादितः वृषाग्निं वृषणं वरन्दपाङ्गर्भगं समुद्रियम् अग्न आयाहि वीतयरुतगुं सत्यम् ओषधयः प्रतिगृह्णीताग्निमेतगुं शिवमायन्तमभ्यत्रयुष्मान् यस्य न विश्वा अमतीर्निषेदन्नो मपदुर्मतिगुं हनत ओषधयः प्रतिमोदध्वमेनं पुष्पावते सुविप्पलाः अयं वो गर्भऋत्वियः पत्नगुं सधस्थमासदत विपादसा पृथुना शोषुचानो बाधस्वद्विषो रक्षसो अमीवाः सुशर्मणो बृहतः शर्मणि स्यामग्नेरहगुं स्वहवस्य प्रणीतौ आपोहिष्ठामयो भुवस्तान ऊर्जे तथातना महेर्णाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मारङ्गमामपो यस्य क्षयाय जन्मथा आपो जनयथा जनः मित्रः सखुं सृज्य पृथिवीं भूमिं चक्ष्योतिषा सह सुजातं चातवेदसमग्निं वैश्वानरं विभुम् अयक्ष्मायत्वा सकं सृजामि प्रजाभ्यः विश्वे त्वा देवा वैश्वानराः
सकं सृजन्त्वा नष्टवेन छन्दसाङ्गिरस्वत रुद्राः संवृत्य पृथिवीं बृहज्योतिः समेधिरे तेषां भानुरजस्र इच्छुक्रो देवेषु रोचते सकं सृष्टां वसुभिरुद्रैर्धीरैः कर्मण्यामृतम् हस्ताभ्यां पृथ्वीं कृत्वा सिनेवाले करोतु ताम् सिनेवाले सुखपर्दा सुकुलीरास्वौ पशा सा तुभ्यमदिते मह ओखान् दधातु हस्तयोः उखान् करोतु शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं यथोपस्थे साग्निर्मिभर्तु गर्भः मखस्य शिरोऽसि यज्ञस्य पदे स्तः वसवस्त्वा कृण्वन्तु गायत्रेण छन्दसाङ्गिरस्त्वत्पृथिव्यसि रुद्रास्त्वा कृण्वन्तु त्रैष्टवेन छन्दसाङ्गिरस्त्वदन्तरिक्षमस्यादित्यास्त्वा कृण्वन्तु जागतेन छन्दसाङ्गिरस्त्वद्यौरसि विश्वे देवा वैश्वानराः कृण्वन्त्वानुष्टवेन छन्दसाङ्गिरस्त्वद्विशो ध्रुवाचि धारयामय प्रजां रायस्पोषं गौपत्यकं सुवीर्यकं सजातान् यजमानायादित्यैरास्नास्यरितस्ते बिलं गृह्णातु पान्तेन छन्दसाङ्गिरस्वत कृत्वा यसा महे मुखां मृन्मये योनिमग्नये तां पुत्रेभ्यः सम्प्रायच्छदति श्रवयानिते वसवस्त्वाधूपयन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वाधूपयन्तु त्रैष्टवेन छन्दसाङ्गिरस्त्वदादित्यास्त्वाधूपयन्तु जागतेन छन्दसाङ्गिरस्वद्विश्वे देवा वैश्वानराधूपयन्त्वानुष्टवेन छन्दसाङ्गिरस्त्वरिन्द्रस्त्वाधूपयत्वङ्गिरस्वद्वरुणस्त्वाधूपयत्वङ्गिरस्वतदितिस्त्वा देवी विश्वदेव्यावदे पृथिव्या सदस्तेऽङ्गिरस्वत्खनत्ववटदेवानां त्वा पत्नीर्देवीर्विश्वदेव्यावदे पृथिव्या सदस्तेऽङ्गिरस्वत्तरतोकधिषणास्त्वा देवीर्विश्वदेव्यावदे पृथिव्या सदस्तेऽङ्गिरस्वदभिर्धतामुखेऽग्नास्त्वा देवीर्विश्वदेव्यावदे पृथिव्या सदस्तेऽङ्गिरस्वच्छवयन्तु खेवरोत्रयोजनयस्त्वा देवीर्विश्वदेव्यावदे पृथिव्या सदस्तेऽङ्गिरस्वत्पचन्तु मित्रैतामुखां पचैषामाभेदे एतान् ते परिदधाम्यभित्यै अभीमां महिनादिवं मित्रो बभूव सप्रथाः उतः श्रवसा पृथिवीं मित्रस्य दर्शनीरुतः श्रवो देवस्य सानसिं जुम्नं चित्रश्रवस्तमम् देवस्त्वा सवितोऽत्वपतु सुपाणिः स्वङ्गुरिः सुबाहुरुतशक्त्या अपद्यमाना पृथिव्या शादिश आपृणा उत्तिष्ठ बृहते भवोर्ध्वा तिष्ठध्रुवा त्वम्
वसवस्त्वाच्छन्दन्त गायत्रेण छन्दयाङ्गिरस्त्वद्रुद्रास्त्वाच्छन्दन्त्वत्रैष्टवेन छन्दसाङ्गिरस्वदादित्या स्वाच्छन्दन्त जागतेन छन्दसाङ्गिरस्वद्विश्वे देवा वैश्वानरा छन्दन्त्वानष्टवेन छन्दसाङ्गिरस्वद समास्त्वाग्नर्तवो वर्धयन्तु संवत्सरा ऋषयो यानि सत्या सन्दिव्येन दीर्घोचनेन विश्वाहि प्रदिश पृथिव्याः सञ्चेध्यस्वाग्ने प्रजबोधयैनमुच्चतिष्ठमहते सौभगाय माचर्षदुपसत्ताते अग्ने ब्रह्माणस्ते यशसः सन्तु मान्ये त्वामग्ने वृणते ब्राह्मणा इमे शिवो अग्ने संवरणे भवानः सपत्नः नो अभिमातिश्चे गये जागृह्य प्रयच्छन् इहैवाग्ने अधिधारयारयं मा त्वानि क्रन्मूर्वचितो निकारिणः क्षत्रमग्ने सुयममस्तु तुभ्यमुपसत्ता वर्धतान्ते अनिष्टुतः क्षत्रेणाग्ने स्वायुस्सकुन्दरस्वमित्रेणाग्ने मित्रधेये यतस्वा सचातानां मध्यमस्था एधिरात्यामग्ने विहव्यो दीदिहीहा अतिनिहो अतिश्रिधोत्यचित्तिमत्तरातिमग्ने विश्वाह्यग्ने दुरिता सहस्वाधा स्मभ्यगुं सह वीरागुं भयन्दाः अनाधृश्यो जातवेदा अनिष्टृतो विराडग्ने क्षत्रवृद्धिर्हीहा विश्वाशा प्रमुञ्चन्मानुषेर्भियः शिवाभिरद्य परिपाहिनो बृहस्पते सवितर्बोधयेन गुंसगुंसितञ्चित्सन्तरागुंसगुंसिषाधे वर्धयेनं महते सौभगाय विश्व एनमनुमदन्तु देवाः यमुत्र भूयादधयद्यमस्य बृहस्पते अभिषस्तेरमुञ्चः प्रत्यौहतामश्विना मृत्युमस्माद्देवानामग्नेभिषजाशजेभिः उद्वयन्तमसस्परिपश्यन्तो ज्योतिरुत्तरम् देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् ऊर्ध्वा अस्य समिधो भवन्त्योर्ध्वा शुक्ला शोचीकश्चग्नेः ज्योत्तमा सुप्रतीकस्य सूनोः तनूरपादसुरो विश्ववेदा देवो देवेषु देवः पथानक्तिमध्वा घृतेन मध्वा यज्ञं नक्षसे प्रीणानो नराशकं दोऽग्ने सकृद्देवः सविता विश्ववारः अच्छायमेति शवसा घृतेनेडानो वह्निर्नवसा अग्निगस्सुचो अध्वरेषु प्रयुत्सु स यक्षरस्य महिमानमग्ने स एवन्द्रासु प्रयसः वसुश्चेतिष्ठो वसुधातमश्च द्वारो देवीरन्वस्य विश्वे व्रता ददन्ते अग्नेः पुरव्यजसोधां धावत्यमानाः ते अस्य योषणे दिव्येन यो नावुषासानक्ताः इमै यज्ञमवतामत्फरन्नः दैव्या होतारा पूर्वमत्वरन्नोऽग्नेर्जग्वामविगृणीतम् नुदन्नस्विष्टिम् तिस्रो देवी
तन्त्रिडा सरस्वती भारती मही गृह्णाना तन्नस्तुरीपमद्भुतं पुरुक्षत्वष्टा सुवीरम् राययस्पोषं विश्वतुनाभिमस्मे वनस्पते वसृजारराडस्मना देवेषु अग्निर्हव्यगं शमिता सूदयाति अग्ने स्वाहा कृणुहि जातवेद इन्द्राय हव्यम् विश्वे देवा हविर्तञ्जुषन्ताम् हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं यामुदेवां कस्मै देवाय हविषा विधेम यः प्राणतो निमिषतो महित्वैक इत्रा च जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम य आत्मना यस्य विश्व उपासते परशिशयस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम यस्येमे हिमवन्तो महित्वा यस्य समुद्रगं रसया सहाहुः यस्येमाः प्रदिशो यस्य बाहू कस्मै देवाय हविषा विधेम यं क्रन्दसि अवसादस्तभाने अभ्यैक्षेतां मनसा रेजमाने यत्राधिसूर उदितो वेति कस्मै देवाय हविषा विधेम येनद्यौरग्रा पृथिवी च दृढे येन सुवस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम आपो हयन्महतेर्विश्वमायन्दक्षन्दधाना जनयन्तिरग्निम् ततो देवानां निरवर्तता सुरेकः कस्मै देवाय हविषा विधेम यश्चिदापो महिना पर्यवश्यद्दक्षन्दधाना जनयन्तिरग्निम् यो देवेष्वधिदेव एक आसीत् कस्मै देवाय हविषा विधेम आकोतिमग्निं प्रयुजग्ग स्वाहा मनो मेधामग्निं प्रयुजग्ग स्वाहा चित्तं विज्ञानमग्निं प्रयुजग्ग स्वाहा वाचो विदुतिमग्निं प्रयुजग्ग स्वाहा प्रजापतये मनवे स्वाहा अग्नये वैश्वानराय स्वाहा विश्वे देवस्य नेतुर्मर्तो वृणीत सख्यं विश्वे राय इषुद्यजं वृणीत पुष्यसे स्वाहा मासुभित्था मातुरिषो दृगुंहस्वनेदयस्वसो अम्बदृष्णुवीरयस्वाग्निश्चेदङ्गरिष्यथः दुर्गुंहस्वदेवि पृथिवी स्वस्वय आसुरे वाया स्वधया कृतासे जुष्टं देवानामिदमस्तु हव्यमरिष्टा त्वमुदिः अग्ने अस्मिन् मित्रैतामुखान्तपैषामाभेदे एतान्ते परिदधाम्यलित्यै द्वयन्नः सर्पिरासुरे प्रत्नोः तावरेण्यः सहसस्पुत्रो अद्भुतः परस्या अधिसंवतो वरागम् अभ्यातरा यत्राहमस्मितागम् अवा नमस्या परावतो रोहितश्व इहागहे पुरेश पुरप्रियोऽग्ने त्वन्तरामृधः सीदत्वं मातुरस्या उपस्थे विश्वान्यग्ने वयुना
विद्वान् विद्वान् मयिनामर्चशामा तपसा विशोषशोऽन्तरस्यागं शक्रज्योतिर्विभाहे अन्तरग्ने ऋचात्वमुखायै सदने स्वे तस्यास्वगं हरसादपञ्चातवेदः शिवो भव शिवो भूत्वा मह्यमग्नेथो वेद शिवस्त्वम् शिवाः कृत्वा दिशः सर्वाः स्वायोनिमिह सदः यदग्ने यानि कानि चाते दारूणि दध्मसे तदस्तु रुभ्रमित्कृतं तज्जुषस्वयविष्ठ्या यदत्युपजिह्विकाय त्वं रोऽति सर्पदे सर्वं तदस्तु ते घृतं तज्जुषस्वयविष्ठ्या रात्रिगुं रात्रिमप्रयावं भरन्तोऽश्वायेव तिष्ठते आसमस्मै राजस्पोषेण समिषामतन्तोऽग्रे माते प्रतिवेशारिषामा नाभा पृथिव्याः समिधानमग्निगुं राजस्पोषाय बृहते हवामहे इरं मदं बृहदुक्थं यदत्तञ्जेतारमग्निं मृतनासु सासहिं यास्येना अभीत्वरेरा व्याधिनिरुगणा उता ये स्वेनाये च तस्करास्तागस्ते अग्ने विदधाम्यास्ये दग्गष्ट्राभ्यां बलिं रोञ्जं हे तस्करागम् उदा हनोभ्यागस्तेनान् भगवस्तागस्त्वं खादसुखादितान् ये जनेषु मलिं नवस्तेनासस्तस्करावने ये यक्षेष्वगायवस्तागस्ते दधामिरम्भयोः यो अस्मभ्यमरादीयाद्यश्च नो द्वेषते जनः निन्दाद्यो अस्मान् दिप्साच्च सर्वन्तं मस्मसा कुरु सगुंशितं मे ब्रह्म सगुंशितं वीर्यं बलम् सगुंशितं क्षत्रं जिष्णयस्याहमस्मि पुरोहितः उदेशां बाहू अतिरमुद्वर्च उदूबलम् क्षिणोमि ब्रह्मणा मित्रानन्दयामि स्वाम् अहम् दृशानो रुक्म उर्व्याव्यद्योर्धर्मर्षमाय श्रियेरुचानः अग्निरमृतो अभवत्वयोभिर्यते रञ्जौरजनयत्सुरेताः विश्वारूपाणि प्रतिमुञ्चते कविप्रासावेत् भद्रं द्विपदे चतुष्पदे विनाकमक्यत्सवितावरेण्यो न प्रयाणमुषसो विराजते नक्तोषासा समनसा विरूपे धापयेते शिशुमेककुं समीचे यावाक्षामार्को अन्तर्विभाति देवा अग्निं धारयन्त विनोदाः सुपर्णोऽसि गरुत्मान् त्रिवृत्ते शिरो गायत्रं चक्षुस्तोम आत्मा सामते तनूर्वामदेव्यं बृहद्रथन्तरे पक्षो यज्ञायज्ञियम्बुच्छं छन्दागस्यङ्गानिधिष्ठियाश्चपायोगं शिनामा सुपर्णोऽसि गरुत्मान् दिवं गच्छ सुवःपदा अग्नेयै यज्ञमध्वरं विश्वतः परिपूरसे स यद्देवेषु गच्छति सोमयास्ते मयो भुव ऊतयस्सन्ति दाशुषे ताभिर्नो पिता भव अग्निर्मूर्धा भुवः
त्वन्नः सोमया ते धामानि अचित्ति यच्च कृमारे वेदने दीनैर्दक्षये प्रभोदे पुरुषत्वता देवेषु च सवितर्मानुषेषु च त्वन्नो अत्र स्वतानागतः शोदयित्रे सोनतानां चेतन्ते सुमतीनां यज्ञं दधे सरस्वती पावीरवे कन्या चित्रायुः सरस्वती वीरपत्नी धियन्धात् नाभिरच्छिद्रगुं शरणगुं सजोषादर्गं गृणते षट्मयगुं तदा पूषाका अन्वेतुलः पूषा रक्षत्पर्वतः पूषावाजगुं सनोतुनः शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषरूपे अहनि जौरिवासि विश्वाहि माया अवसिस्वधावो भद्रादे पूषन्यः रातिरस्तु ते वर्णन्तस्वतवसो महित्वनाकन्तस्सुरुचक्रिरे विष्णुर्यत्थावत्वृषणं वदच्युतं वयो न सेदन्नरिबर्हिषि प्रिये प्रचित्रमर्कं गृणते तुरायमारुताय स्वतवसे भरध्वम् ये सहागुंसि सहसा सहन्ते रेजते अग्ने पृथिवी मतेभ्यः विश्वे देवाः द्यावानः पृथिवी इमगुं सिद्धमद्यदि विस्पृशम् यज्ञं देवेषु यच्छताम् प्रभोर्वजे पितरानव्यसेभिर्गेर्भिः कृणध्वगुं सदने ऋतस्य आनो द्यावा पृथिवी दैव्येन जनेन यातं महिमां मरुताम् अग्निः कस्तोमेन बोधय समिधानो अमर्त्यम् हव्या देवेषु नो दधत सह व्यवाडमर्य उषिक्दूतश्च नो हितः अग्निर्धिया समृण्वते शन्नो भवन्तु वाजे वाजे युञ्जानो वाजे वाजे ॐ श्रीगुरुभ्यो नमः हरिः ॐ विष्णोः क्रमोऽस्यभिमातिः गायत्रं छन्द आरोह पृथिवी मनोविक्रमस्वनिर्भक्तः स्वयं विष्णो क्रमोऽस्य विशस्तिः त्रेष्ठुभं छन्द आरोहान्तरिक्ष मनोविक्रमस्वनिर्भक्तः स्वयं विष्णो क्रमोऽसि शत्रो यमो हन्तानुजागतं छन्द आरोहति मनोविक्रमस्वनिर्भक्तः स्वयं विष्णो क्रमोऽसि शत्रो यतो हन्तानुष्टुभं छन्द आरोहदिशो न विक्रमस्वनिर्भक्तः स्वयं विष्मः अक्रन्ददग्निस्तनयन्यवद्योः क्षामारे विहद्विरुधः समञ्जन् सद्यो ज्ञानो विहिमिद्धो अक्षरारोदसे भानुनाभात्यन्तः वर्तेन्दभिन आवर्तस्वायुषा वर्चसा संज्ञा मेधया प्रजया धनेन अग्ने अंगिरश्चतन्ते सन्त्वावृतः सहस्रन्त उपावृतः तासां पोषस्य पोषेण पुनर्नो नष्टमाकृते पुनर्नो दयमाकृते पुनरूर्जानिवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वतः सह रय्यानिवर्तस्वाग्ने बिन्वस्व धारया विश्वप्स्निया विश्वतस्परे उदुत्तमं वरुणपाशमस्मदवाधमं मध्यमग्रश्रथाय
अथा वयमादित्य व्रते तवानागसो अदितये स्याम आत्वाहार्षमन्तरभूर्ध्रुवस्पृष्टा विजाजलिः विशस्त्वा सर्पा वाञ्छन्तस्मिन् राष्ट्रमधिष्ठया अग्रे बृहन्नुषसा मूर्ध्वो अस्तान्निर्जग्मिवान्तमसो ज्योतिषागात् अग्निर्भानुनारुषता स्वङ्ग आजातो विश्वासत्मान्यप्राः सीदत्वं मातुरस्य उपस्थे विश्वान्यग्ने वयुनानि विद्वान् मैनामर्चिषा तपसा विशोषुचोदरस्यागं शुक्रज्योतिर्विभाहे अन्तरग्ने रुचा त्वमुखायै सदने स्वे तस्यास्त्वगुंहरसातपञ्जातवेदः शिवो भव शिवो भूत्वानयवग्ने दोषेद शिवस्वाम् शिवाः कृत्वा दिशः सर्वास्वायोनिमिहासदः गुंसश्वचुषत्वसुरन्तरिक्षसद्धोता वेदिशततिर्दुरोणसत नृषद्वरसदृतसद्व्योमसदस्या गोजारतजा अग्निजारतं बृहता दिवस्परे प्रथमं यज्ञे अग्निरस्मद्विजेयं परिजातवेदाः तृतीयमप्सुमणा अदस्वमिन्धान एनञ्जरते स्वाधेः विद्माते अग्ने त्रेधा त्रयाणि विद्माते सत्मविभृतं पुरुत्रा विद्माते नाम परमङ्गुहाय विद्मातमुत्संयत आजगन्था समुद्रे त्वा नृमणा अप्सन्तर्रक्षायीधे देवो अग्न ऊदन्ना तृतीये त्वा रजसि तस्थिवागुं समृतस्य योनौ महिषा हिन्वन् अक्रन्ददग्निस्तनयन्निवत्यौः क्षामानेर्यद्वेरुधस्तमण्डन् सत्यो यज्ञानो विद्धो अक्षता भानुनाभात्यन्तः उषिक्पावको हरतिस्सु मेधामर्ते स्वग्निरमृतो निधाये इयर्ते धूममर्षम्भरे प्रदुच्छुक्रेण शोचिषाद्यामि नक्षता विश्वस्य केतुर्भुवनस्य गर्भ आरोदसी अपूर्णाध्यायमानः येणञ्जिलत्रिमविनत्परायञ्जनाय दग्निमयजन्तमञ्च श्रीणामुदारो धरुणोरयीणां मनीषाणां प्रापणस्तोमगोपाः वसो सोनः सहसो अप्सुराजा विभात्यग्र उषसां विधानः यस्ते अद्य कृणवद्भद्रशोचे पूपन्नेव घृतवन्तमग्ने प्रतन्नय प्रतरां वस्यो अच्छाविद्युं नन्देव भक्तय्यविष्ठा आरम्भजसौ श्रवसेष्वग्न उक्त आवजस्य माने प्रियः सूर्ये प्रियो अग्नाभवात्युज्जातेन भिदनुत्यनुत्वैः त्वामग्ने यजमाना नद्यो न विश्वावसोनि दधिरेवार्याणि त्वया भयद्रविणमिच्छमाना व्रजङ्गो मन्तमुषिजो विवव्रुः दृश्यानो रुक्म उर्व्याव्यद्यौ दुर्मर्षमाय श्रियेर्षानः कव्यरमृतो अभवद्वयोभिर्यदेनन्द्यौ रजनयत्सुरेताः अन्नपदेन्नस्य नो देह्यनमीवस्य शुष्मिणः
प्रप्रदातारन्दारिष ऊर्जन्नोधेः द्विपदे चतुष्पदे उत त्वा विश्वे देवा अग्ने भरन्तु चित्तिभिः स नो भव शिवतमः सुप्रतीको विभावसु प्रेदग्नेश्योतिष्मानया हि शिवेभिरर्चिभिस्त्वम् बृहद्भिर्भानुभिर्भासन्माहि पुंसे स्तनुवा प्रजाः समेधाग्निन्दुवस्य न घृतैर्बोधयता तिथिम् आस्मिन् हव्याजुहोतना प्रप्रायमग्निर्भरतस्य शृण्वे यत्सूर्यो न रोचते बृहद्भाः अभियः पूर्वं ऋतनासुतस्थौ दीदाय दैव्यो अदितिः शिवो नः आपो देवी प्रतिगृह्णीतमस्मै तत्सोमे कृणुत्वं सरभावुलोके तस्मै नमन्ताञ्जनयः स्वपत्नीर्मातेव पुत्रं बिभृता स्वेनम् अप्स्वग्रे सधिष्ठवसौषधीरनुरुध्यसे गर्भे सञ्जायसे पुनः गर्भो अस्योषधीनां गर्भो वनस्पतीनां गर्भो विश्वस्य भूतस्याग्ने गर्भो अपामसे प्रसद्य भस्मनायोनिमपश्च पृथिवीमग्ने सकुंसृज्य मातृभिस्तं ज्योतिष्मान् पुनरासदः पुनरासज्य सदनमपश्च पृथिवीमग्ने शेषे मातुर्यथोपस्थेन्दरस्यागं शिवतमः पुनरोर्जानिवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वदः सहरय्यानिवर्तस्वाग्ने बिन्वस्वधारया विश्वप्स्निया विश्वतस्परे पुनस्त्वा नित्या रुद्रावसवः सविन्धताम् पुनर्ब्रह्माणो वसुनेदयज्ञैः घृतेन त्वं तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः बोधानो अस्य वचसो यविष्ठवकुम्भिष्ठस्य प्रभृतस्य स्वधावः प्रीयदित्वो अनृत्वो गृणादिवन्दारस्ते तनुवं वन्दे अग्ने सबोधिसूरिर्मघवा वसुधा वा वसुपतिः युयोध्यस्मद्वेषागुंसे अपेतवेतविच सर्वदातो ये त्रस्थपुराणाये च नूतनाः अदादिरय्यमोऽवसानं पृथिव्या अक्रन्दिमं पितरो लोकमस्मे अग्नेर्भस्मास्यग्नेर्पुरेशमसि संज्ञानमसि कामधरणं मयते कामधरणं भूयात् संयावः प्रियास्तनुवः सम्प्रिया हृदयानि वः आत्मा वो अस्व सम्प्रियः सम्प्रियास्तनुवो मम अयगुंसो अग्निर्यस्मिन् सोममिन्द्रस्तुतन्दते जठरे वावशादः सहस्रियं वाजमत्यन्नसप्तिगुंससवान् संसूयसे जातवेदः अग्ने दिवो अर्णमच्छादिगास्यच्छा देवाकुम् ओचिषे ऋष्णियाये या परस्ताद्रोचने सूर्यस्य याश्चावस्तादुपरिष्ठन्त आपः अग्ने यत्ते दिवि वर्जः पृथिव्या यदोषधेष्वप्सु वा यजत्रा
येनान्तरिक्षमुर्वा तदन्धत्वेषः स भानुरण्डवो नृजक्षाः पुरीशासो अग्नय प्रावणेभिः सजोषसः नृषन्तागुं हव्यमाहुतमनमीवा इशो महीः इडामग्ने पुरुतगुं सगुं सलिङ्गो शश्वत्तवगुं हवमानाय साधा स्यान्नः सोनः सनयो विडावाग्ने साते मतिर्भूत्वस्मे अयन्ते यो निरऋत्वियो यतो जातो अरोचथाः तञ्जानन्दग्न आरोहानो वर्धया रयम् चिदस्तया देवतयाङ्गिरस्वध्रुवासीदपरिचितसितया देवतयाङ्गिरस्वध्रुवासीदलोकं मृणचिद्रं मृणाथो शिवात्वम् इन्द्राग्ने त्वा बृहस्पतिरस्मिनयो नावसीषदन्न ता अस्य सूददोहसः सोमकः श्रीणन्ति वृष्णयः सन्मन् देवानां विशस्त्रिष्वारोचने दिवः समितगुं सङ्कल्पेत गुं संप्रियौ रोजिष्णो सुमनस्य मानौ इशमूर्जमभिसंवसानौ संवामनागुंसि संव्रता समुचित्तान्याकरम् अग्ने पुरेशाधिपा भवात्वन्नः इशमूर्जय्यरमानाय धेहि पुरेशस्त्वमग्नेरयिमान् पुष्टिवागुम् असि शिवाः कृत्वा ऋषः सर्वाः स्वायोनिमिहासरः भवदन्नः समनसौ समोकसावरेपसौ मा यज्ञगुं ह्यगुं दृष्टं मा यज्ञपतिञ्जातवेदसौ शिवो भवतमद्यनः मा देवपुत्रं पृथिवी पुरीशमग्निर्गस्वेयो नावभारुखा तां विश्वैर्देवैरऋतभिः संविधानः प्रजापतिर्विश्वकर्मा विमुञ्चतो यतस्य पारेरसः शुक्रं ज्योतिरजायत तन्नः परषदति द्विषोऽग्रे वैश्वानरः स्वाहा नमस्सुते निररुते विश्वरूपे यस्मयं विचृता बन्धमेतम् यमेन त्वय्यं या संविधानोत्तमन्नाकमनिरोहयेमम् यत्ते देवी निरृतिरा भवन्तदावग्रीवा स्वविचर्यम् इदं ते तद्विश्राम्यायुषो न मध्या तथा देवः पितमद्य प्रमुक्तः यस्यास्ते अस्याः क्रूर आसञ्जुहोम्येषां बन्धानामवतर्जनाय भूमिर्दत्त्वा जनाभिर्निर्वृतिर्दत्त्वाहं परिवेद विश्वतः असन्वन्तमयजमानमिच्छस्तेन स्येद्यां तस्करस्यान्वेषे अन्यमस्मरिच्छसाद इत्यानमो देवि निरृते तुभ्यमस्तु देवी महन्निरृतिं वन्दमानः पितेव पुत्रं दशयेव चोभिः विश्वस्य या जायमानस्य वेदशिरः शिरः प्रतिसूरीविदष्टे निवेशनः सङ्गमनो वसूनां विश्वारूपाविदष्टे शुचिभिः देव इव सविता सत्यधर्मेन्द्रो न तस्वौ समरे पथीनाम् संवरत्रा दधातन निराहावान् कृणोतना सिञ्चामः
पाटमुद्रिणं वयं विश्वाहातस्तमक्षितम् निष्कृताः वमभटकुं सुवरत्रकुं सुषेचनम् उद्रिणकुं सिञ्चे अक्षितम् सीरायुञ्जन्ति कवयो युगाभितन्वत पृथक् सीरा देवेषु सुम्नया युनक्तसीरावियुगातनोदकृते यो नौ वपते हवीजम् गिरा च सृष्टिः सभरा असन्नो नेदेय इत्स्मृण्या वक्पमायत लाङ्गलं पवीरवगुं सुषेवगं सुमतिच्छरो उदित्कृशति कामविम्प्रभर्यं च पीवरे प्रस्थावद्रथवाहनम् शुनन्नः पालावितदन्तो भूमिगं शुनङ्केनाशा अभियन्तो वाहान शुनं पर्जन्यो मधुना पयोभिः शुनासेरा शुनमस्मासु रत्नम् कामं कामदुःखे रुक्ष्ममित्राय वरुणाय च इन्द्रायाग्नये पूष्ण ओषधेभ्यः प्रजाभ्यः घृतेन सीता मधुना समक्ता विश्वैर्देवैरनुमता मरुद्भिः ऊर्जस्वते पयसा पिन्वमाना सीते पयसाभ्यावृत्स्वा